अग्नाविष्णू सजोषसेमा। ॐ अग्नाविष्णू सजोषसेमा। वर्धन्तु वाङ्गिरः। वर्धन्तु वाङ्गिरः। द्युम्नैर्वाजेभिरागतम्। द्युम्नैर्वाजेभिरागतम्। वाजश्च मे प्रसवश्च मे। वाजश्च मे प्रसवश्च मे। प्रयतिश्च मे प्रसितिश्च मे। प्रयतिश्च मे प्रसितिश्च मे। धीतिश्च मे क्रतुश्च मे। धीतिश्च मे क्रतुश्च मे। स्वरश्च मे श्लोकश्च मे। स्वरश्च मे श्लोकश्च मे। श्रावश्च मे श्रुतिश्च मे। श्रावश्च मे श्रुतिश्च मे। ज्योतिश्च मे सुवश्च मे। ज्योतिश्च मे सुवश्च मे। प्राणश्च मे पानश्च मे। प्राणश्च मे पानश्च मे। व्यानश्च मे सुश्च मे। व्यानश्च मे सुश्च मे। चित्तं च म आधीतं च मे। चित्तं च म आधीतं च मे। वाक्च मे मनश्च मे। वाक्च मे मनश्च मे। चक्षुश्च मे श्रोत्रं च मे। चक्षुश्च मे श्रोत्रं च मे। दक्षश्च मे बलं च म। दक्षश्च मे बलं च म। ओजश्च मे सहश्च म। ओजश्च मे सहश्च म। आयुश्च मे जरा च म। आयुश्च मे जरा च म। आत्मा च मे तनूश्च मे। आत्मा च मे तनूश्च मे। शर्म च मे वर्म च मे। शर्म च मे वर्म च मे। अङ्गानि च मे स्थानि च मे। अङ्गानि च मे स्थानि च मे। परोगुंषि च मे शरीराणि च मे। परोगुंषि च मे शरीराणि च मे। ज्येष्ठ्यं च म आधिपत्यं च मे। ज्येष्ठ्यं च म आधिपत्यं च मे। मन्युश्च मे भामश्च मे। मन्युश्च मे भामश्च मे। अमश्च मेऽम्भश्च मे। अमश्च मेऽम्भश्च मे। जेमा च मे महिमा च मे। जेमा च मे महिमा च मे। वरिमा च मे प्रथिमा च मे। वरिमा च मे प्रथिमा च मे। वर्ष्मा च मे द्राघुया च मे। वर्ष्मा च मे द्राघुया च मे। वृद्धं च मे वृद्धिश्च मे। वृद्धं च मे वृद्धिश्च मे। सत्यं च मे श्रद्धा च मे। सत्यं च मे श्रद्धा च मे। जगच्च मे धनं च मे। जगच्च मे धनं च मे। वशश्च मे त्विषिश्च मे। वशश्च मे त्विषिश्च मे। क्रीडा च मे मोदश्च मे। क्रीडा च मे मोदश्च मे। जातं च मे जनिष्यमाणं च मे। जातं च मे जनिष्यमाणं च मे। सूक्तं च मे सुकृतं च मे। सूक्तं च मे सुकृतं च मे। वित्तं च मे वेद्यं च मे। वित्तं च मे वेद्यं च मे। भूतं च मे भविष्यच्च मे। भूतं च मे भविष्यच्च मे। सुगं च मे सुपथं च म। सुगं च मे सुपथं च म। ऋद्धं च मऋद्धिश्च मे। ऋद्धं च मऋद्धिश्च मे। क्लृप्तं च मे क्लृप्तिश्च मे। क्लृप्तं च मे क्लृप्तिश्च मे। मतिश्च मे सुमतिश्च मे। मतिश्च मे सुमतिश्च मे। शञ्च मे मयश्च मे। शञ्च मे मयश्च मे। प्रियञ्च मेऽनुकामश्च मे। प्रियञ्च मेऽनुकामश्च मे। कामश्च मे सौमनसश्च मे। कामश्च मे सौमनसश्च मे। भद्रञ्च मे श्रेयश्च मे। भद्रञ्च मे श्रेयश्च मे। वस्यश्च मे यशश्च मे। वस्यश्च मे यशश्च मे। भगश्च मे द्रविणञ्च मे। भगश्च मे द्रविणञ्च मे। यन्ता च मे धर्ता च मे। यन्ता च मे धर्ता च मे। क्षेमश्च मे धृतिश्च मे। क्षेमश्च मे धृतिश्च मे। विश्वञ्च मे महश्च मे। विश्वञ्च मे महश्च मे। संविच्च मे ज्ञात्रञ्च मे। संविच्च मे ज्ञात्रञ्च मे। सोश्च मे प्रसोश्च मे। सोश्च मे प्रसोश्च मे। सीरञ्च मे लयश्च मा। सीरञ्च मे लयश्च मा। ऋतञ्च मे मृतञ्च मे। ऋतञ्च मे मृतञ्च मे। अयक्ष्मञ्च मे नामयच्च मे। अयक्ष्मञ्च मे नामयच्च मे। जीवातुश्च मे दीर्घायुत्वञ्च मे। जीवातुश्च मे दीर्घायुत्वञ्च मे। अनमित्रञ्च मे भयञ्च मे। अनमित्रञ्च मे भयञ्च मे। सुगञ्च मे शयनञ्च मे। सुगञ्च मे शयनञ्च मे। शोषा च मे सुदिनञ्च मे। शोषा च मे सुदिनञ्च मे। ऊर्च मे सूनृता च मे। ऊर्च मे सूनृता च मे। पयश्च मे रसश्च मे। पयश्च मे रसश्च मे। घृतञ्च मे मधु च मे। घृतञ्च मे मधु च मे। सग्धिश्च मे सपीतिश्च मे। सग्धिश्च मे सपीतिश्च मे। कृषिश्च मे वृष्टिश्च मे। कृषिश्च मे वृष्टिश्च मे। जैत्रञ्च म औद्भिद्यञ्च मे। जैत्रञ्च म औद्भिद्यञ्च मे। रयिश्च मे रायश्च मे। रयिश्च मे रायश्च मे। पुष्टञ्च मे पुष्टिश्च मे। पुष्टञ्च मे पुष्टिश्च मे। विभु च मे प्रभु च मे। विभु च मे प्रभु च मे। बहु च मे भूयश्च मे। बहु च मे भूयश्च मे। पूर्णञ्च मे पूर्णतरञ्च मे। पूर्णञ्च मे पूर्णतरञ्च मे। अक्षितिश्च मे कूयवाश्च मे। अक्षितिश्च मे कूयवाश्च मे। अन्नञ्च मे क्षुच्च मे। अन्नञ्च मे क्षुच्च मे। व्रीहयश्च मे यवाश्च मे। व्रीहयश्च मे यवाश्च मे। माषाश्च मे तिलाश्च मे। माषाश्च मे तिलाश्च मे। मुद्गाश्च मे खल्वाश्च मे। मुद्गाश्च मे खल्वाश्च मे। गोधूमाश्च मे मसुराश्च मे। गोधूमाश्च मे मसुराश्च मे। प्रियङ्गवश्च मेणवश्च मे। प्रियङ्गवश्च मेणवश्च मे। श्यामाकाश्च मे नीवाराश्च मे। श्यामाकाश्च मे नीवाराश्च मे। अश्मा च मे मृत्तिका च मे। अश्मा च मे मृत्तिका च मे। गिरयश्च मे पर्वताश्च मे। गिरयश्च मे पर्वताश्च मे। सिकताश्च मे वनस्पतयश्च मे। सिकताश्च मे वनस्पतयश्च मे। हिरण्यं च मे यश्च मे। हिरण्यं च मे यश्च मे। सीसं च मे त्रपुश्च मे। सीसं च मे त्रपुश्च मे। श्यामं च मे लोहं च मे। श्यामं च मे लोहं च मे। अग्निश्च म आपश्च मे। अग्निश्च म आपश्च मे। वीरुधश्च म ओषधयश्च मे। वीरुधश्च म ओषधयश्च मे। कृष्टपच्यं च मे कृष्टपच्यं च मे। कृष्टपच्यं च मे कृष्टपच्यं च मे। ग्राम्याश्च मे पशव आरण्याश्च। ग्राम्याश्च मे पशव आरण्याश्च। यज्ञेन कल्पन्ताम्। यज्ञेन कल्पन्ताम्। वित्तं च मे वित्तिश्च मे। वित्तं च मे वित्तिश्च मे। भूतं च मे भूतिश्च मे। भूतं च मे भूतिश्च मे। वसु च मे वसतिश्च मे। वसु च मे वसतिश्च मे। कर्म च मे शक्तिश्च मे। कर्म च मे शक्तिश्च मे। अर्थश्च म एमश्च म। अर्थश्च म एमश्च म। इतिश्च मे गतिश्च मे। इतिश्च मे गतिश्च मे। अग्निश्च म इन्द्रश्च मे। अग्निश्च म इन्द्रश्च मे। सोमश्च म इन्द्रश्च मे। सोमश्च म इन्द्रश्च मे। सविता च म इन्द्रश्च मे। सविता च म इन्द्रश्च मे। सरस्वती च म इन्द्रश्च मे। सरस्वती च म इन्द्रश्च मे। पूषा च म इन्द्रश्च मे। पूषा च म इन्द्रश्च मे। बृहस्पतिश्च म इन्द्रश्च मे। बृहस्पतिश्च म इन्द्रश्च मे। मित्रश्च म इन्द्रश्च मे। मित्रश्च म इन्द्रश्च मे। वरुणश्च म इन्द्रश्च मे। वरुणश्च म इन्द्रश्च मे। त्वष्टा च म इन्द्रश्च मे। त्वष्टा च म इन्द्रश्च मे। धाता च म इन्द्रश्च मे। धाता च म इन्द्रश्च मे। विष्णुश्च म इन्द्रश्च मे। विष्णुश्च म इन्द्रश्च मे। अश्विनौ च म इन्द्रश्च मे। अश्विनौ च म इन्द्रश्च मे। मरुतश्च म इन्द्रश्च मे। मरुतश्च म इन्द्रश्च मे। विश्वे च मे देवा इन्द्रश्च मे। विश्वे च मे देवा इन्द्रश्च मे। पृथिवी च म इन्द्रश्च मे। पृथिवी च म इन्द्रश्च मे। अन्तरिक्षं च म इन्द्रश्च मे। अन्तरिक्षं च म इन्द्रश्च मे। द्यौश्च म इन्द्रश्च मे। द्यौश्च म इन्द्रश्च मे। दिशश्च म इन्द्रश्च मे। दिशश्च म इन्द्रश्च मे। मूर्धा च म इन्द्रश्च मे। मूर्धा च म इन्द्रश्च मे। प्रजापतिश्च म इन्द्रश्च मे। प्रजापतिश्च म इन्द्रश्च मे। अगुंशुश्च मे रश्मिश्च मे। अगुंशुश्च मे रश्मिश्च मे। अदाभ्यश्च मे। अदाभ्यश्च मे। अधिपतिश्च म। अधिपतिश्च म। उपागुंशुश्च मे। उपागुंशुश्च मे। अन्तर्यामश्च म। अन्तर्यामश्च म। ऐन्द्रवायवश्च मे। ऐन्द्रवायवश्च मे। मैत्रावरुणश्च म। मैत्रावरुणश्च म। आश्विनश्च मे। आश्विनश्च मे। प्रतिप्रस्थानश्च मे। प्रतिप्रस्थानश्च मे। शुक्रश्च मे मन्थी च मा। शुक्रश्च मे मन्थी च मा। आग्रयणश्च मे। आग्रयणश्च मे। वैश्वदेवश्च मे ध्रुवश्च मे। वैश्वदेवश्च मे ध्रुवश्च मे। वैश्वानरश्च मरुतुग्रहाश्च मे। वैश्वानरश्च मरुतुग्रहाश्च मे। अतिग्राह्याश्च मा। अतिग्राह्याश्च मा। ऐन्द्राग्नश्च मे वैश्वदेवश्च मे। ऐन्द्राग्नश्च मे वैश्वदेवश्च मे। मरुत्वतीयाश्च मे। मरुत्वतीयाश्च मे। माहेन्द्रश्च मा। माहेन्द्रश्च मा। आदित्यश्च मे सावित्रश्च मे। आदित्यश्च मे सावित्रश्च मे। सारस्वतश्च मे पौष्णश्च मे। सारस्वतश्च मे पौष्णश्च मे। पात्नीवतश्च मे हारियोजनश्च मे। पात्नीवतश्च मे हारियोजनश्च मे। इध्मश्च मे बर्हिश्च मे। इध्मश्च मे बर्हिश्च मे। वेदिश्च मे धिष्णियाश्च मे। वेदिश्च मे धिष्णियाश्च मे। सृचश्च मे चमसाश्च मे। सृचश्च मे चमसाश्च मे। ग्रावाणश्च मे स्वरवश्च म। ग्रावाणश्च मे स्वरवश्च म। उपरवाश्च मे। उपरवाश्च मे। अधिशवणे च मे। अधिशवणे च मे। द्रोणकलशश्च मे। द्रोणकलशश्च मे। वायव्यानि च मे। वायव्यानि च मे। पूतभृच्च म आधवनीयश्च म। पूतभृच्च म आधवनीयश्च म। आग्नीध्रञ्च मे। आग्नीध्रञ्च मे। हविर्धानञ्च मे। हविर्धानञ्च मे। गृहाश्च मे सदश्च मे। गृहाश्च मे सदश्च मे। पुरोडाशाश्च मे। पुरोडाशाश्च मे। पचताश्च मे। पचताश्च मे। अवभृतश्च मे स्वगाकारश्च मे। अवभृतश्च मे स्वगाकारश्च मे। अग्निश्च मे घर्मश्च मे। अग्निश्च मे घर्मश्च मे। अर्कश्च मे सूर्यश्च मे। अर्कश्च मे सूर्यश्च मे। प्राणश्च मेऽश्वमेधश्च मे। प्राणश्च मेऽश्वमेधश्च मे। पृथिवी च मे दितिश्च मे। पृथिवी च मे दितिश्च मे। दितिश्च मे द्यौश्च मे। दितिश्च मे द्यौश्च मे। शक्वरीरङ्गुलयो दिशश्च मे। शक्वरीरङ्गुलयो दिशश्च मे। यज्ञेन कल्पन्तां ऋक्च मे। यज्ञेन कल्पन्तां ऋक्च मे। साम च मे स्तोमश्च मे। साम च मे स्तोमश्च मे। यजुश्च मे दीक्षा च मे। यजुश्च मे दीक्षा च मे। तपश्च मरुतुश्च मे। तपश्च मरुतुश्च मे। व्रतं च मे। व्रतं च मे। अहोरात्रयोर्वृष्ट्या। अहोरात्रयोर्वृष्ट्या। बृहद्रथन्तरे च मे। बृहद्रथन्तरे च मे। यज्ञेन कल्पेताम्। यज्ञेन कल्पेताम्। गर्भाश्च मे वत्साश्च मे। गर्भाश्च मे वत्साश्च मे। त्र्यविश्च मे त्र्यवी च मे। त्र्यविश्च मे त्र्यवी च मे। दित्यवाट् च मे दित्यौही च मे। दित्यवाट् च मे दित्यौही च मे। पञ्चाविश्च मे पञ्चावी च मे। पञ्चाविश्च मे पञ्चावी च मे। त्रिवत्सश्च मे त्रिवत्सा त्रिवत्सा च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट् च मे तुर्यौही च मे तुर्यवाट् च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च म पष्ठवाच्च मे पष्ठौही च म उक्षा च मे वशा च म उक्षा च मे वशा च म वृषभश्च मे वेहच्च मे वृषभश्च मे वेहच्च मे अनड्वाञ्च मे धेनुश्च म अनड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुम् चक्षुर्यज्ञेन कल्पतागुम् श्रोत्रं यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे पञ्च च मे सप्त च मे नव च म 11 च मे नव च म 11 च मे 13 च मे 15 च मे 13 च मे 15 च मे 17 च मे 19 च म 17 च मे 19 च म 21 मे 23 मे 21 मे 23 मे 25 मे 27 मे 25 मे 27 मे 29 म 31 मे 29 म 31 मे 33 मे 33 मे 4 मे 4 मे 8 च मे 8 च मे 12 च मे 16 च मे 12 च मे 16 च मे 20 मे 20 मे 24 मे 24 मे 28 मे 28 मे 32 मे 32 मे 36 मे 36 मे 40 मे 40 मे 44 मे 44 मे 48 मे 48 मे वाजश्च प्रसवश्च वाजश्च प्रसवश्च अपिजश्च क्रतुश्च अपिजश्च क्रतुश्च सुवश्च मूर्धा च सुवश्च मूर्धा च व्यष्णियश्च व्यष्णियश्च अन्त्यायनश्चान्त्यश्च अन्त्यायनश्चान्त्यश्च भौवनश्च भौवनश्च भुवनश्चाधिपतिश्च भुवनश्चाधिपतिश्च। ॐ इडादेवहूः ॐ इडादेवहूः मनुर्यज्ञनीः मनुर्यज्ञनीः बृहस्पतिरुक्था मदानि बृहस्पतिरुक्था मदानि शगुंसि षद्विश्वे देवाः शगुंसि षद्विश्वे देवाः सोक्ता। सूक्तवाचः पृथिवी। सूक्तवाचः पृथिवी। मातर्मा माहि गुंसीर्। मातर्मा माहि गुंसीर्। मधुमनिष्ये मधुजनिष्ये। मधुमनिष्ये मधुजनिष्ये। मधुवक्ष्यामि मधुवदिष्यामि। मधुवक्ष्यामि मधुवदिष्यामि। मधुमतीं देवेभ्यो। मधुमतीं देवेभ्यो। वाचमुद्यासगुम्। वाचमुद्यासगुम्। शुश्रूषेण्याम्। शुश्रूषेण्याम्। मनुष्येभ्यस्तं मा देवा। मनुष्येभ्यस्तं मा देवा। अवन्तु। अवन्तु। शोभायै पितरोऽनुमदन्तु। शोभायै पितरोऽनुमदन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। हरिः ॐ।